पात्रम धीभक्तिगुणारणमीरीन्द्र प्रवणम वंदे रम्यजातर मुनि तस्मै रामानुजार्याय नमः परमयोगिने यश्रुतिस्मृतिसूत्राणाहम् अन्तर्ज्वरमशीषमत्। ईशावास्योपनिषदि त्रयोदशः मन्त्रः, तत्र क्रमानुरोधेन वेदान्ताचार्यभाष्यम् एवञ्च कूरनारायणभाष्यं च। अन्यदेवाहुः संभवादन्यदाहुरसंभवात् इति शुश्रुमधीराणां येनस्तद्व्याचचक्षिरे। इतः प्राक्तने मन्त्रे यः विद्यायाः उपासनं करोति, अविद्यायाः उपासनं करोति इति अनयोः द्वयोः अपि अन्धतमप्रवेशः प्रोक्तः। इदानीम् अत्र सम्भूतिञ्च विनाशञ्च इत्युक्त्वा तयोः अपि अन्धतमप्रवेशः एव भवति इति उपपादितम्। ये असम्भूतिमुपासते ते ततो भूयैव तमः इति। इदानीं तर्हि तत् कीदृशम् इति चेत् तत् उभाभ्यामपि भिन्नम्। काभ्यां? संभव असंभवाभ्यां सर्वथा भिन्नम् इति उपपादयति। संभवात् संभूतेः अपेक्षयापि एवम् असंभवात् संभूतिः नाम ब्रह्म अनुभूतिः। ब्रह्मतत्त्वेन सह संभवः अनुभवविशेषः। एवम् असम्भूतिः इति चेत् सम्भूतिभिन्नं। किं तत्? उपासनभिन्नं, मानदम्भादिराहित्यं, निषेधः। केवलं मानदम्भादिहिंसा स्थेयादि राहित्यं भवति चेत् तत् साधनं किं प्रति? उपासनस्य कृते। सम्भूतेः उपासनस्य भिन्नत्वेन रूपेण विद्यमानं यद्वर्तते मानदम्भास्तेयहिंसादीनां निवृत्तिः, तत् यद्यपि अङ्गं तर्हि केवलं तत्रैव भवति चेत्, अनुभवो नास्ति चेत् ब्रह्मप्रतिपत्तिः न भवति, अमृतत्वप्राप्तिः न भवति। यदि केवलं ब्रह्मानुभवः इत्येवं रूपेण तत्रैव भवति, मानदम्भस्तेयादिनिवृत्तिः न भवति, तदानीमपि तत्र अमृतत्वप्राप्तिः न भवति। अतः वक्ति संभवात् अन्यदेव, असंभवात् अपि अन्यदेव इति आहुः। आहुः इति धीराणां, धिया रममाणानां बुद्धिमतां उपासकानां प्रतिभाशालिनां परस्तात् नः व्याचचक्षिरे, अस्मत्कृते व्याख्यानादिकमवाप्तम्। वयं तु एतावदेव जानीमः, संभवात् अपि अन्यत्, असंभवात् अपि अन्यत्। संभवो नाम ब्रह्मानुभवः, उपासनम्। असंभवो नाम संभवभिन्नं, नाम उपासनभिन्नम्। उपासनभिन्नम् उपासनस्य अङ्गभूतं किम्? हिंसा, स्थेय, मान, दम्भादिनिवृत्तिः। तदस्ति चेदेव खलु उपासनस्य कृते योग्यो भवति, उपासनादिकं कर्तुं शक्नोति। एतदेव नास्ति चेत्, केवलम् उपासनं करोति चेदपि अमृतत्वप्राप्तिः न,
केवलम उपासनं करोति केवलम एतदेव अनुतिष्ठति तंभास्ते यादि निवृत्तिमेव तस्करादि निवृत्तिमेव अनुभवं न करोति उपासनं न करोति तदानीमपि न प्राप्तिः अतः वदति संभवात् असंभवादपि एतत् भिन्नमेव अन्यदेव एति नः अस्माकं तत् यत् तत् व्याचचक्षिरे व्याख्यातवन्तः इत्यर्थः तदेव अत्र ईशावास्यप्रकाशिकायां दर्शयति किं तर्हि मोक्षसाधनम् इति चेत् उपासनमेव न उपासनादपि अन्यत् उपासनस्य अङ्गभूतरूपेण विद्यमाना हिंसास्तेयादि निवृत्ति यदस्ति तदपेक्षयापि भिन्नमेव सम्भवात् सम्भूतेः असम्भवात् असम्भूतेः इत्यर्थः भिन्नमेव केवलात् सम्भवात् असम्भवाच्च मोक्षसाधनम् इत्याकारकम् अन्यदेव इति उपनिषदः आहुः ज्ञायते अतः इति उपनिषदः आहुः इति चेत् कः आहुः इति चेत् उपनिषदेव वक्ति इत्यर्थः अतः उपनिषदः आहुः लिडुत्तमः आहुः इति लिट्लकारे उत्तमपुरुषे प्रयोगः पूर्ववत् स्पष्टम् अवशिष्टम् इति धीराणां परस्तात् नः व्याचचक्षिरे अस्मत्कृते व्याख्यानम् उपलब्धम् इत्यर्थः इति तत्र वेदान्ताचार्यभाष्येऽपि किमपि विशिष्टरूपेण नास्ति अत्र तच्छब्दः समुच्चित्य अनुसन्धेयतया वक्ष्यमाणद्वितयं वक्ति इति शुश्रूमधीराणां ये नः तद्व्याचचक्षिरे इत्यस्ति खलु तत् मोक्षसाधनं व्याचचक्षिरे एताभ्यां द्वाभ्यामपि भिन्नमेव तत् अमृतत्वप्राप्तिहेतुभूतं तत् साधनम् उपायरूपेण विद्यमानं सम्भवः अपि उपाय मोक्षसाधनम् अमृतत्वसाधनं नास्ति असम्भवः अपि अमृतत्वसाधनं नास्ति इति व्याचचक्षिरे किं व्याचचक्षिरे तत् व्याचचक्षिरे किम् अग्रे यत् वक्ष्यमाणं वर्तते उपायत्वेन रूपेण तत् व्याचचक्षिरे इत्यर्थः इति मोक्षसाधनरूपेण एतदेव भविष्यति इति व्याचचक्षिरे अन्यदेवाहुः सम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येनस्तद्व्याचचक्षिरे तर्हि किं तत् साधनम् इति चेत् सम्भवोऽपि न असम्भवोऽपि न उपासनमपि मा न उपासनं ब्रह्मप्राप्तिकृते साधनभूतम् उपासनभिन्नं सम्भूतिभिन्नं किं तत् हिंसास्तेयचौर्यनिवृत्त्यादिकं यद्वर्तते हिंसास्तेयमानदम्भादिनिवृत्तिः तदपि मोक्षसाधनं न इत्युक्तं चेत् तर्हि किं साधनं तर्हि चेत् स्पष्टरूपेण वक्ति उभयगुंसः इति अग्रिमे मन्त्रे चतुर्दशे मन्त्रे सम्भूतिञ्च विनाशञ्च यस्तद्वेदोभयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते यः उभयगं सह वेद किं सः सम्भूतिं विनाशञ्च सह वेद अत्र सम्भूतिशब्दः सम्यक् भूतिः सम्बन्धः उपासनं वक्ति सर्वत्र पूर्वं सम्भूतिभिन्नत्वेन रूपेण असम्भूतिः उक्तः इदानीं सम्भूतिभिन्नत्वेन रूपेण विनाशः इत्युच्यते सम्भूतिञ्च विनाशञ्च नाम सम्भूतिञ्च असम्भूतिञ्च इत्यर्थः सम्भूतिः इति चेत् उपासनम् असम्भूतिः इति चेत् किं तर्हि चेत् असम्भूतिः इति चेत् उपासनभिन्नं यत् मानदम्बहिंसास्तेयादि निवृत्तिः यत् उभयमपि अपेक्षितम् इत्यर्थः उपासनमपि अपेक्षितं मानदम्बहिंसास्तेयादि निवृत्तिः अपि अपेक्षितम् एतदुभयगुंसः यः
अनुष्ठानं करोति उपायरूपेण स्वीकरोति सः एव अमृतमश्नुते। कथम् अमृतमश्नुते इति चेत् तद्वक्ति विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते। विनाशेन नाम असम्भूत्या, नाम सम्भूतिभिन्नेन, केन? मान दम्भ हिंसास्तेयादि निवृत्त्या इत्यर्थः। असम्भूतिः मानदम्भ हिंसास्तेयादि निवृत्तिः। सत्यं खलु, सत्यं वद धर्मञ्चरा इत्यादिरूपेण उपपाद्यमानं सर्वमपि उपासनस्य कृते अङ्गभूतं, पूर्वाङ्गभूतं। तदस्ति चेदेव पापनिवृत्तिः भवति, मृत्युं तीर्त्वा विनाशेन असम्भूत्या मानदम्भहिंसास्तेयादि निवृत्त्या किं भवति? मृत्युतरणं भवति, नाम पापनिवृत्तिः भवति। सम्भूत्या उपासनेन भगवतः योगेन अनुसन्धानेन अमृतत्वं प्राप्नोति। अश्नुते अमृतमश्नुते इति स्पष्टरूपेण। तर्हि अमृतत्वसाधनं किमिति चेत् उभयगम् इत्युक्तं। यथा पूर्वं विद्याञ्च विद्याञ्च यस्तद्वेद उभयगुं सः स एव अमृतमश्नुते इत्युक्तं। कथम्? अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते। अविद्यया नाम कर्मणा, नित्यनैमित्तिकप्रायश्चित्तादिकर्मणा मृत्युतरणं भवति। एवं विद्यया नाम परमपुरुषस्य ब्रह्मविद्यया उपासनेन अमृतत्वं प्राप्नोति। इदानीमत्रापि एतदेव वक्ति, सम्भूतिः परमपुरुषस्य सम्बन्धः योगः यो वर्तते सः उपासनसाध्यः एव खलु। अतः सम्भूतिशब्देन सम्यक् योगः नाम निरन्तरमनुसन्धानं, ध्यानम् उच्यते, नाम उपासनमुच्यते। उपासनेन अमृतत्वं प्राप्नोति, परन्तु केवलेन उपासेन न, अपि तत् कृते असम्भूतिरपि अपेक्षिता। किं तत्? सम्भूतिभिन्नरूपेण विद्यमान मानदम्भहिंसास्तेयादि निवृत्तिः अपि अपेक्षिता। यत् तद् तेन अङ्ग अनुष्ठानेन मृत्युतरणं भवति, सम्भूत्या अमृतत्वं प्राप्नोति इति पूर्वं यथा विद्याञ्च विद्याञ्च इत्यनेन प्रोक्तं, तद्वदत्रापि सम्भूतिञ्च विनाशञ्च इत्येवं रूपेण स्पष्टप्रतिपत्त्यर्थम् एतादृश अर्थानुसन्धानपुरस्सरम् अत्र उपपारयति इत्यर्थः। तत्र वेदान्ताचार्यभाष्यम् अत्रापि अन्यत् इत्युक्तं, यत् यस्तद् विनाशेन मृत्युं तीर्त्वा सम्भूत्या अमृतमश्नुते। पूर्वम् अन्यत् इत्युक्तं खलु, विद्यापेक्षयापि अन्यत्, अविद्यापेक्षयापि अन्यत्, सम्भूत्यपेक्षयापि अन्यत्, असम्भूत्यपेक्षयापि अन्यत् इत्युक्तं खलु। तदन्यत् किम् इति चेत्, यद् यत् अन्यत् इत्युक्तं तद् उक्तं विवृण्वन् विद्याङ्गम् उभय अनुसन्धानमाः, विद्यायाः ब्रह्मविद्यायाः अङ्गरूपेण। केवलं ब्रह्मविद्यया प्राप्तिर्न भवति खलु, ब्रह्मविद्यायाः अङ्गरूपेण एतदुभयमपि अनुसन्धेयं। किम् अनुसन्धेयं? सम्भूतिः एवञ्च असम्भूतिः परमपुरुषेण सह निकटः, निकटः एवञ्च विभेदः अपि न भवितुमर्हति तादृशः सम्बन्धः अनुसन्धेयः, नाम निरन्तरसम्बन्धः अनुसन्धेयः। तदेव सम्भूतिः इति शब्देन उच्यते, तदेव स्पष्टयति इति उभयानुसन्धानमाः सम्भूतिं च सः इत्येतावत्पर्यन्तम्, उभयगुं सः इत्येतावत्पर्यन्तं तस्यैव फलप्रदर्शनेन अवश्यकर्तव्यतां स्थापयति। तस्यैव अवश्यकर्तव्यतां स्थापयति विनाशेन इत्यनेन। एतद् उभयमेव तस्य साधनं भवति। कथम् उभयं साधनं भवति इति चेत् एतद्वारा। अतः उभयमपि अवश्यं कर्तव्यं। किम् उभयं? सम्भूतिः एवञ्च असम्भूतिः, एतदुभयमपि कर्तव्यं। कुतः? विनाशेन मृत्युतरणं भवति, सम्भूत्या अमृतत्वप्राप्तिः भवति। एकैकस्य एकैकं फलमपि वर्तते, एतदुभयमस्ति चेदेव अमृतत्वप्राप्तिः इत्यर्थः इति। अनुसन्धीयमानेन विनाशेन प्रतिबन्धमपोह्य, विनाशेन नाम असम्भूत्या
नाम मानदंभस्ते यादि निवृत्त्या प्रतिबंधः अपगच्छति यावत्पर्यन्तं मानं दंभः स्तेयम् इत्यादिकं भवति तावत्पर्यन्तं तु प्रतिबंधस्यैव सत्वात् परमपुरुषेण सह सम्भूतिरेव न भवति सम्बन्धः एव न भवति नाम गाढः सम्बन्धः एव न भवति भगवन्तमपि केवलं अर्चायां विद्यमानमपि केवलं पाषाणमित्येव मनुते सः यदा च सम्भूतिः गाढः अभवत् इति भवति तर्हि अङ्गानुष्ठानं तस्य समीपे सम्यगस्ति इत्यर्थः मानदम्भस्थेयादि निवृत्त्यादि अङ्गानुष्ठानं वर्तते इत्यर्थः तादृश अङ्गानुष्ठानमस्ति चेत् प्रतिबन्धनिवृत्तिर्भवति यदा च प्रतिबन्धः गतः तदानीमेव कारणेन कार्यसाधनं यावत्पर्यन्तं वह्निरस्ति इति चेत् तेन दाहो न भवति वह्नेः दाहस्य प्रतिबन्धकरूपेण विद्यमान मण्यादीनाम् अभावः अपि भवेत् चन्द्रका मण्यादिकमस्ति चेत् प्रतिबन्धो भवति दाहो न भवति एवं रूपेण अत्रापि प्रतिबन्धकः एषः मानदम्भस्तेयादिकं मानदम्भस्तेयादीनां निवृत्तिः अस्ति चेत् अङ्गस्य विद्यमानत्वात् प्रतिबन्धः अपगतः इति कृत्वा विद्यया नाम सम्भूत्या अमृतमश्नुते अतः तत् स्पष्टयति अत्र यत् अवश्यकर्तव्यतां विनाशेन प्रतिबन्धमपोह्य सम्भूत्या नाम अनुभवेन गाढसम्बन्धेन निरन्तरध्यानेन अनुसन्धीयमानया किं प्राप्नोति ब्रह्म प्राप्नोति मोक्षमधितिष्ठति इत्यर्थः अमृतत्वं प्राप्नोति अतः सम्भूतिविनाशानां सम्भूतिविनाश अनुसन्धानरूपे अङ्गे सम्भूतिविनाशरूप विनाश अनुसन्धानरूपे अङ्गे स्तुत्यर्थं यतोचितम् अङ्गिफलनिर्देशः इत्यर्थः सम्भूतिविनाश अनुसन्धानं सम्भूत्यनुसन्धानम् एवञ्च असम्भूत्यनुसन्धानं विनाशानुसन्धानम् एतदुभयम् अङ्गरूपम् अङ्गरूपस्य अस्य अनुसन्धानमस्ति चेदेव अङ्गिप्राप्तिः नाम ब्रह्मप्राप्तिः भवति अङ्गस्य स्तुत्यर्थमेव अयं मन्त्रः अङ्गं नास्ति चेत् अङ्गिप्राप्तिः न भवति तत्तु स्पष्टरूपेण सर्वत्रापि कार्यादिषु अस्माभिः अवगतमेव अतः एतयोः अङ्गत्वात् उभयोः एव अङ्गत्वात् एकेन अङ्गेनापि न प्राप्तिः अत एव उक्तं पूर्वम् अन्धन्तमः प्रविशन्ति ये सम्भूत्यामुपा ये असम्भूत्या असम्भूतिमुपासते ततोऽप्यन्धन्तमः प्रविशति ये सम्भूत्याम् सम्भूत्यामेव वर्तन्ते इत्येवं रूपेण केवल मानदम्भहिंसास्तेयादि निवृत्तेः एव अनुष्ठानं कुर्वन्तो वर्तन्ते चेत् तेन किं भवति अमृतत्वप्राप्तिः न भवति नाम ब्रह्मप्राप्तिः न भवति न तद्विहाय केवलं भगवतः सम्बन्धमेव अनुतिष्ठन्तो भवन्ति हिंसास्तेयादिकमेव वर्तते तर्हि ततोपि अन्धन्तमः आगच्छन्ति ज्ञायते हिंसास्तेयादि निवृत्तिरपि नास्ति भगवदनुभवो वर्तते तदानीं ततोऽप्यन्धन्तमः यदिदानीम् अस्माकं स्थितिः तादृशी वर्तते अतः भगवदनुभवं करोमि भगवदनुभवे वर्तामहे वयम् इत्येवं रूपेण विचिन्त्य सार्वकालिकरूपेण भगवदनुसन्धाने एव वयं भवामः परन्तु अङ्गभूतहिंसास्तेय हिंसा मानदम्भहिंसास्तेयादि निवृत्तौ वयं न स्मः तेन किं भवति ततोऽप्यन्धतमप्राप्तिः एव इत्येवं रूपेण स्पष्टरूपेण उपनिषदेव उपपादयति तद्वक्ति अत्र अनुसन्धीयमानया ब्रह्म प्राप्नोति सम्भूतिविनाश अनुसन्धानरूपे अङ्गे स्तुत्यर्थं यथोचितम् अङ्गिफलनिर्देशः अङ्गिफलं किं ब्रह्मप्राप्तिः इत्यर्थः इति अत्र वेदान्ताचार्याः व्याख्यानान्तरमपि एकं दर्शयन्ति अत्र यद्वा इति यद्वा विनाशेन मृत्युं तीर्त्वा इति पूर्वं प्रोक्तं खलु विनाशेन मृत्युं तीर्त्वा सम्भूत्या अमृतमश्नुते इत्यस्ति खलु उत्तरपादः मन्त्रस्य उत्तरार्थः तत्र यद् मृत्युं तीर्त्वा इति पूर्वोक्त स्वरूपशब्दे विरूपार्थपरिहाराय विनाशशब्देन मानदम्भादीनां हिंसास्तेयादीनां बहिर्मुखेन्द्रियवृत्तीनाञ्च विनाशो विवक्षितः पश्यन्तु पूर्वं
असंभूतिः इत्येवं रूपेण उक्तः, तस्यैव इदानीं विनाशेन इति शब्दप्रयोगः क्रियते। कस्य विनाशेन? असंभूतिशब्देन योऽयं प्रोक्तः, असंभूतिशब्देन योऽयं प्रोक्तः हिमानदम्भहिंसास्तेयादिकं तेषां विनाशेन इत्यर्थः। अतः असंभूतिस्थाने यद्यपि सम्भूतिभिन्नम् असंभूतिः इत्येवं रूपेण खलु वक्तव्यमासीत् तन्नोक्तम् अत्र कथनवेलायाम्। अत्र विनाशेन इत्येवं रूपेण वदति। कस्य विनाशेन इति चेत् मानदम्भहिंसास्तेयादीनां विनाशेन, नाम अङ्गरूपेण विद्यमानानाम् एतेषां निवृत्त्या इत्यर्थः। एतेषां निवृत्त्या किं भवति? मृत्युतरणं भवति। अतः विनाशेन इति पूर्वोक्तस्वरूपशब्दे पूर्वं सम्भूतिः असम्भूतिः इत्यासीत्, इदानीं तस्य विरूपं करोति, सम्भूतिः विनाशः इति वदति। एतत् विरूपार्थपरिहाराय विनाशशब्देन किं वक्ति? मानदम्भादीनां हिंसास्तेयादीनां, मानं दम्भः हिंसास्तेयं भवति चेत् किं भवति? इन्द्रियं बहिर्मुखमेव भवति, अन्तर्मुखमेव न भवति इत्यर्थः। एतत् स्पष्टं, यस्य इन्द्रियम् अन्तर्मुखम् अध्यात्ममुखं भगवन्मुखं तत्कृते हिंसास्तेयमानदम्भादिषु प्रवृत्तिरेव न भवति, तत्कृते सर्वं समानम्। यद् सः समत्वं प्राप्तवान् भवति, यद् मानदम्भादिकं सर्वमपि तत्कृते समानं, कुत्रापि सः पण्डितः भवति इत्यर्थः। यः समबुद्धिः वर्तते स एव खलु पण्डितः। मानदम्भादिकं वर्तते चेत् तस्य समबुद्धिः नास्ति इत्यर्थः। मानदम्भादिकं किमर्थं भवति इति चेत् इन्द्रियं बहिर्मुखं भवति, नाम अन्तर्मुखम् अध्यात्ममुखम् आत्ममुखं न भवति इत्यर्थः। यदि अन्तर्यामिरूपेण विद्यमानस्य तस्य परमपुरुषस्य अनुसन्धाने एव निरन्तरं वर्तते, तत्कृते बाह्यसुखादिकं किमपि गणनायामेव नायाति। यदि च गणनायामेव नायाति, तद्विषयकं चिन्तनमेव न करोति, तद्विषयकं चिन्तनं सर्वमपि समानमेव, मानमागतं चेदपि समानम्, अपमानमभूत् चेदपि समानम्, एवञ्च तास्कर्यं तु न भवत्येव, तस्करभावः एव नास्ति तत्कृते। अतः तत् अङ्गानुष्ठानम् अत्यन्तं परिपूर्णरूपेण अभवत् इति भवितुमर्हति। अतः स्पष्टयन्ति अत्र हिंसास्तेयादीनां बहिर्मुख इन्द्रियवृत्तीनां च विनाशः विवक्षितः। हिंसास्तेयादिकमपि न भवेत्, बहिर्मुख इन्द्रियवृत्तिः अपि न भवेत्, नाम विषयोपरागी न भवेदित्यर्थः। इति विषयोपरागः यदा भवति तदानीमेव एतत् सर्वं धनकनकादिषु आशा प्रका आशादिकम् आयाति चेदेव खलु तत्र दम्भास्तेयादिकं तत्र प्रवृत्तं भवति इत्यर्थः। अतः विरुद्धनिवृत्तिरूप अङ्गसेवनेन विरुद्धं किं? मानदम्भादिकं तन्निवृत्तिः नाम तद्विनाशः, तन्न तद्राहित्यं। तादृशस्य अङ्गस्य सेवनेन दम्भास्तेय स्तेयादिनिवृत्तिरूप अङ्गसेवनेन किं भवति? समाधिकृते विरोधिरूपेण विद्यमानानां, ज्ञायते तद्वदति, समाधिविरोधिरूपेण विद्यमानानां पापानाम् अपाकरणं भवति। नाम समाधिः इति चेत् सम्भूतिः, तदानीं सम्भूतिर्भवति, समाधिर्भवति, समाधिनिष्पत्तिरूप समाधिनिष्पत्तिः भवति चेत् समाधिनिष्पत्तिः एव ब्रह्मप्राप्तिः। समाधिः पूर्णा इति चेत्, सफला इति चेत् ब्रह्मप्राप्तिः, मोक्ष एव, अमृतत्वप्राप्तिरेव, प्रतिबन्धकनिवृत्तिः अपि अभूत्। एवं समाधिरूप अङ्गस्य पूर्णाङ्गस्य अनुष्ठानमपि अभूत्, एवञ्च ब्रह्म प्राप्नोत्येव सः इत्यर्थः। इति तदेव अश्नुते सम्भूत्या, तदेव अश्नुते नाम ब्रह्मैव अश्नुते इत्यर्थः। अत्र सम्भूतिविनाशशब्दाभ्यां सृष्टिप्रलयादिविवक्षया मृत्युतरण अमृतत्वप्राप्तिरूपफलविभागवचनस्य औचित्यलवोऽपि नोपलभ्यते। अन्ये केचन विपक्षिणः एतस्य मन्त्रस्य व्याख्यानावसरे विरुद्धम् अर्थादिकम् उपपादयन्तो भवन्ति, परन्तु तद् अर्थादिकं पूर्वापर अन्वये क्लेशमेव उपपादयन्ति।
ते किं वदन्ति सम्भूतिः विनाशः सम्भूतिः नाम सृष्टिः विनाशो नाम लयः इत्येवं रूपेण वदन्ति सम्भूतिविनाशाभ्यां सृष्टिप्रलयाभ्यां उभाभ्याम् अनुष्ठानाभ्यां कथं ब्रह्मप्राप्तिः भवितुमर्हति तदन्वये एव न भवितुमर्हति अतः पूर्वतनमन्त्र अर्थ अनुसन्धान अनुगुणम् अत्र अर्थानुसन्धानादिकं व्याख्यानादिकं कर्तव्यमासीत् अतः तद्वदन्ति सम्भूतिविनाशशब्दाभ्यां केचन सृष्टिप्रलयादिरूप अर्थविवक्षया किं वदन्ति सृष्ट्या मृत्यु सृष्ट्या प्रलयेन मृत्युतरणम् एवञ्च सृष्ट्या अमृतत्वप्राप्तिः इत्येवं रूपेण उपपादनं कुर्वन्ति तादृशविभागवचनम् अत्र सार्थकं न भवति औचित्यं नास्ति उचितं नास्ति इत्यर्थः वक्तुं शक्यते सम्भूतिः उत्पत्तिः विनाशः लयः इत्येवं रूपेण वक्तुं शक्यते परन्तु तद्वचनं पूर्वतनमन्त्र अनुगुण्यमपि नास्ति एवञ्च उचितता अपि एतस्य कृते सृष्टिप्रलयस्य प्रसक्तिः अपि नास्ति अत्र अतः औचित्यमपि नास्ति इति तत् वयं व्याख्यानादिकं नाङ्गीकुर्मः इति अत्र उपपादनं कृत्वा परिपूरयन्ति अत्र च प्रकाशिकायां कूरनारायणमुनयः अपि एतादृशमेव अर्थानुसन्धानं भगवद् रामानुजाचार्यैः श्रीभाष्यादिषु प्रवर्तितमेव अर्थतत्त्वम् उपपादयितुं तदनुगुणमेव व्याख्यानं कुर्वन्ति अन्यत् इत्युक्तं विवृणोति पूर्वं सम्भूतिः अपेक्षया अन्यत् असम्भूत्यपेक्षयापि अन्यत् इत्युक्तं खलु विद्यापेक्षयापि अन्यत् अविद्यापेक्षयापि अन्यत् इति ततोपि प्राग् यदुक्तं तद्वत् उक्तस्य तस्य अन्यत् इत्याकारकस्य शब्दस्य अर्थतत्त्वं विवृणोति सम्भूतिञ्च अन्यत् किं तत् इति चेत् उभयं सम्भूतिञ्च विनाशञ्च उभयगुंसः इत्येवं रूपेण सम्भूतिञ्च सम्भूति इत्येतत् किं ब्रह्मसम्भूतिः समाधिः इत्यर्थः सम्यक् पूर्णरूपेण भगवति लीनता निरन्तरं भगवदनुसन्धानं नाम उपासनमेव समाधिरेव इत्यर्थः उपासनेन इत्यर्थः समाध्या समाधिरूपब्रह्मानुभूतिञ्च विनाशञ्च मानदम्भहिंसास्तेय पूर्वं प्रोक्तं खलु वेदान्तदेशिकैः व्याख्यानान्तरे बहिरिन्द्रियप्रगरतिः इति बहिर्मुखेन्द्रियत्वं बहिर्मुखेन्द्रियत्वमपि विरुद्धमेव खलु इन्द्रियं बहिर्मुखं भवति चेत् भगवदनुसन्धानं न भवति तदपि प्रतिबन्धकमेव प्रथमम् इन्द्रियम् अन्तर्मुखं कर्तव्यं तदानीमेव मानदम्भादिकं सर्वमपि समानं भवति तदानीमेव स्थेयादिषु अयं प्रवृत्तः एव न भवति अतः एतत् सर्वम् अपि अत्र ग्राह्यम् इति बहिर्मुखेन्द्रिय इन्द्रियवृत्तिविशेषरूपाः ये योगविरोधिनः वर्तन्ते योगस्य सम्भूतेः भगवदनुसन्धानस्य कृते विरोधिनः खलु अष्टाङ्गयोगं कर्तुं प्रवृत्तः मानदम्भादिकमेव तस्मिन् अस्ति हिंसास्तेयादिकमेव करोति एवञ्च इन्द्रियं सर्वदा बहिर्मुखमेव वर्तते किं तत्कृते योगः सिद्ध्यति न सर्वथा अतः इमे सर्वेपि योगविरोधिनः योगविरोधिनाम् एतेषां निवृत्तिः अपि भवेत् नाम प्रतिबन्धकनिवृत्तिः भवेत् प्रतिबन्धकनिवृत्तिः भवेत् भवति चेत् साधनेन उपासनेन उपायेन ब्रह्मसम्भूतिः भवति ब्रह्मप्राप्तिः भवति इत्यर्थः अतः समाध्या ब्रह्मप्राप्तिः असम्भूत्या ज्ञायते मृत्युतरणम् इत्यर्थः इति तदेव वदति तेषां विनाशं वर्जनञ्च इति एतत् उभयं यो वेद अते यो विद्वान् सहैव अनुसन्धानं करोति कथम् अङ्गाङ्गिभावेन अङ्गी उपासनम् अङ्गं मानदम्भस्तेयादीनां निवृत्तिः निवृत्त्या प्रतिबन्धकनिवृत्तिः अते अङ्गमानदम्भादीनां निवृत्त्या प्रतिबन्धकनिवृत्तिः उपायेन फलप्राप्तिः अमृतत्वप्राप्तिः मोक्षप्राप्तिः इत्यर्थः इति अङ्गाङ्गिभावेन यः सः वेद सहैव एतदुभयमपेक्षितम् इत्येवं रूपेण यः विद्वान् वेद सम्यग् रूपेण निपुणः यः प्रतिभाशाली विजानाति सः किं प्राप्नोति विनाशेन निषेव्यमाणेन विनाशेन
निषेव्यमानेन चेत् अनुभाव्यमानेन उपास्यमानेन विनाशेन अनुसंधीयमानेन विनाशेन केन मानदं भास्तेय बहिर्मुखेन्द्रिय निवृत्त्यादिना इत्यर्थः। यद् यः निवृत्त्यादिना विरोधि निवृत्ति रूप उपा निवृत्ति रूप अंगसेवनेन विरोधि निवृत्ति ही एकम अंगमेव खलु प्रतिबंधक निवृत्ति ही तत्सेवनेन मृत्युं समाधि विरोधि रूपं पापं मृत्युं तरति यत् पापं तरति इत्यर्थः। समाधेः कृते विरोधि रूपेण विद्यमान पापादिकं अहंभावादिकं सर्वमपि अपगच्छति इत्यर्थः। यद् गतं पापमेव नास्ति तर्हि अयं समाधेः योग्यो भवति समाध्यनुष्ठानं कृत्वा नाम उपासनं कृत्वा निरन्तरं भगवदनुसन्धानं भगवदाराधनरूपं कृत्वा तमेव आप्नोति इति उक्त्वा अपाकृत्य निष्पन्नया सम्भूत्या यदि विरोधिनिवृत्तिः भवति तदानीमेव सम्भूतिः सम्भूतिः निष्पद्यते। योगः साधारणो नास्ति योगप्रतिबन्धकः निवृत्तः चेदेव योगः सिद्धो भवति। इन्द्रिये एव चाञ्चल्यमस्ति सः अष्टाङ्गयोगार्थं यमनियमाद्यनुष्ठानार्थमेव योग्यो नास्ति। तर्हि अन्तिम अङ्गं यदस्ति मुख्यम् अङ्गिरूपेण विद्यमाना समाधिः सा कथं भवति? इन्द्रियनिग्रहः एव नास्ति तर्हि समाधिं नाम भगवतः अनुसन्धानमेव कर्तुं न प्रभवति। यतोहि चञ्चलं मनः अपि चञ्चलम् इन्द्रियमपि निर्गच्छति अतः अवाप्तुं न शक्नोति। अतः तत् स्पष्टयति अत्र विरोधिनिवृत्तिरूप अङ्गसेवनेन तीर्त्वा निष्पन्नया सम्भूत्या अमृतमश्नुते कथम् इति चेत् प्राप्तिरूपां सम्भूतिमेव एषः अश्नुते प्राप्नोति इति भावः। अत्र अयमेव दम्भादिविनाशः बृहदारण्यके तस्मात् ब्राह्मणः पाण्डित्यन्निर्विद्य बाल्येन तिष्ठासेत् इत्युक्तम्। इदमेव दम्भादिविनाशः एव नमग अहङ्कारादिकं न भवेत् कुत्र? पण्डिते उपासके भगवदनुसन्धाननिरते तदर्थं वक्ति। तस्मात् एवं रूपेण विद्यमानत्वादेव हेतोः किं वक्ति? ब्राह्मणः ब्रह्म अनुसन्धाता परमपुरुषस्य भगवतः निरन्तर उपासनकर्ता किं कुर्यात्? पाण्डित्यं निर्विद्य पाण्डित्यमायाति चेत् अहंभावः आयाति अहमेव पण्डितः अहमेव ज्ञातुं प्रभवामि अहमेव वक्तुं प्रभवामि किमपि सूक्ष्मादिसूक्ष्मं भवेत् तदवगन्तुं प्रभवामि इत्येवं रूपेण पाण्डित्यं दम्भः आयाति। दम्भः उपासनस्य कृते विरोधी अत एव प्रोक्तं यदि पण्डितः इति भवति तत्सविधे पाण्डित्यस्य भङ्गः गर्वः न भवति। अतः पाण्डित्यमपि निर्विद्य उदासीनभावेन एकस्मिन् पार्श्वे एव संस्थाप्य सः बालवत् तिष्ठति। यथा बालः तत्समीपे बुद्धेः प्रतिभायाः अभावात् दासानुदासो भूत्वा सर्वेषां सविधे नतमस्तको भवति तथा पण्डितः अपि ब्राह्मणः अपि परमपुरुषस्य उपासकः अपि बालसदृशः एव भवति। पाण्डित्येन गर्वादिकं नावाप्नोति यः कोऽपि यत्किमपि वक्ति चेत् दासभावेनैव तदपि कर्तुं सः पुरतः एव स्थितो भवति इत्यर्थः। तदेव अत्र स्पष्टयति अत्र बाल्यशब्देन बाल्यशब्देन विद्याङ्गतया विहितः बाल्यशब्देन बाल्येन तिष्ठासे चेत् वयसा बालो भवेत् इत्येवं रूपेण नार्थः। यद् बुद्धिः अतितीक्ष्णा चेदपि यथा शिशुः बालः दासरूपः विनीतः भवति तद्वत् अयं विनीतः भवति इत्यर्थः इति। तत् अङ्गरूपम् इत्यर्थः कस्मै? उपासकस्य कृते एतद् अङ्गम् इत्यर्थः गर्वराहित्यम् एतत् एकम् अङ्गम् इत्यर्थः। अत्र सम्भूतिविनाशशब्दाभ्यां तदेव वदति पुनः सम्भूतिविनाशशब्दाभ्याम् अन्ये केचन विपक्षिणः किं वदन्ति? सृष्टिप्रलयादिकं वदन्ति। सृष्टिप्रलयविवक्षया कार्यहिरण्यगर्भस्य अव्याकृतप्रधानस्य च उपासनं विधीयते।
ಏನ ಸೃಷ್ಟಿಪ್ರಳಯಾದಿಕಂ ಸ್ವೀಕೃತ್ಯ ಕಸ್ಯ ಉಪಾಸನ ಮಾತ್ರ ವಿಧೀಯತೆ ಇದೆ ಚೇತ್ ಭಗವತಃ ಉಪಾಸನನ್ನ ಅಪಿತು ಕಾರ್ಯ ಹಿರಣ್ಯ ಗರ್ಭಸ್ಯ ಯೋಯಂ ಪರಮಪುರುಷೇಣ ಯದ ಸಮಷ್ಟಿ ಸೃಷ್ಟಿಯ ಸೃಷ್ಟ ವರ್ತತೆ ಹಿರಣ್ಯ ಗರ್ಭ ತಸ್ಯ ಕಾರ್ಯಮೇವ ತಸ್ಯೈವ ಅರ್ಥ ಅರ್ಥಾನುಸಂಧಾನಂ ತಸ್ಯೈವ ಉಪಾಸನಂ ಅಯಂ ಮಂತ್ರ ವಿಧೀಯತೆ ಇದು ವದಂತಿ ಪರಂತು ಈಶಾವಾಸ್ಯಮಿದಂ ಸರ್ವಂ ಇತ್ಯಾದಿ ಉಪನಿಷತ್ ಪರಿಪೂರ್ಣ ರೂಪೇಣ ಬ್ರಹ್ಮವಿದ್ಯಾಯೇಷ ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಪರಮಪುರುಷಸ್ಯೈವ ಖಲು ಉಪಾಸನಂ ಭವೇತ್ ನತು ಹಿರಣ್ಯಗರ್ಭಸ್ಯ ಅಂಗವಿದ್ಯಾ ನಾಸ್ತಿ ಏಷ ಸಾಕ್ಷಾತ್ ಬ್ರಹ್ಮವಿದ್ಯಾ ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಹಿರಣ್ಯಗರ್ಭಸ್ಯ ಅಂಗರೂಪೇಣ ಉಪಾಸನಂ ಇತ್ಯೇವಂ ರೂಪೇಣ ವ್ಯಾಖ್ಯಾನಾದಿಕಂ ಅನ್ಯಾನ್ಯರೀತ್ಯಾ ಕುರ್ವಂತಿ ಶಾಂಕರಾದಯಃ ಅವ್ಯಾಕೃತ ಪ್ರಧಾನಸ್ಯ ಚ ಉಪಾಸನಂ ವಿಧೀಯತೆ ಇತಿ ಶಾಂಕರ ವ್ಯಾಖ್ಯಾನಂ ಯದ್ವರ್ತತೆ ತತ್ ಅಸ್ಮತ್ಕೃತೆ ಸರ್ವಥಾ ಅನುಪಪನ್ನಂ ತಥಾ ಸತಿ ಮೃತ್ಯುತರಣ ಅಮೃತತ್ವ ಪ್ರಾಪ್ತಿ ರೂಪ ಫಲಸ್ಯ ಮೃತ್ಯುತರಣಂ ಅಮೃತತ್ವ ಪ್ರಾಪ್ತಿ ಇತಿ ಅನಯೋ ಫಲಯೋ ಉಪವಾದನಮಪಿ ಉಚಿತಮೇವ ನ ಭವತಿ ವಿನಾಶೇನ ಮೃತ್ಯುಂ ತೀರ್ತ್ವಾ ವಿದ್ಯಯ ಅಮೃತ ಸಂಭೂತ್ಯ ಅಮೃತಮಶ್ನುತೆ ಇತ್ಯಂ ರೂಪೇಣ ಉಪಪಾದನಮಸ್ತಿ ತರ್ಹಿ ಸೃಷ್ಟಿಪ್ರಳಯಮುಕ್ತ ಫಲಂ ಏವಂ ರೂಪೇಣ ಉಚ್ಯತೆ ಚೇತ್ ಅನಯೋ ಪೂರ್ವ ಉಪಪಾದನಂ ಕಿಂ ವಿದ್ಯಾಂಗರೂಪೇಣ ಹಿರಣ್ಯಗರ್ಭಸ್ಯ ಉಪಾಸನಂ ಹಿರಣ್ಯಗರ್ಭಸ್ಯ ಉಪಾಸನೇನ ಮೃತ್ಯುತರಣಂ ಅಮೃತತ್ವ ಪ್ರಾಪ್ತಿರ್ಭವತಿ ವಾ ಎತ್ತತ್ ಪರಸ್ಪರ ವಿರುದ್ಧಂ ಉಚಿತಮೇವ ನಾಸ್ತಿ ಅತಃ ಅನುಚಿತಮೇವ ತದ್ವ್ಯಾಖ್ಯಾನಂ ಭವತಿ ಮಂತ್ರಸ್ಯ ಅರ್ಥಾನುಸಂಧಾನೇನ ಅತಃ ತಾದೃಶಂ ವ್ಯಾಖ್ಯಾನಂ ಅಸ್ಮತ್ಕೃತೆ ಉಪಪನ್ನಮೇವ ನ ಇತಿ ಸ್ಪಷ್ಟರೂಪೇಣ ನಿರಾಕರಣ ಭಾವಃ ಯೋಯಂ ವೇದಾಂತ ದೇಶಿಕೈಃ ಪ್ರದರ್ಶಿತಃ ತತ್ ಉಪಪಾದಯಂತಿ ಅತ್ರ ಇತ್ಯರ್ಥಃ ಸಂಭೂತಿಂಚ ವಿನಾಶಂಚ ಯಸ್ತದ್ವೇದೋಭಯಗುಂಸಃ ವಿನಾಶೇನ ಮೃತ್ಯುಂ ತೀರ್ತ್ವಾ ಸಂಭೂತ್ಯಾಮೃತಮಶ್ನುತೆ ಅಗ್ರೆ ಮಂತ್ರದ್ವಯಂ ಇತಿ ಮನ್ಯೆ ಹಿರಣ್ಮಯೇನ ಪಾತ್ರೇಣ ಇದು ಸ್ಯಾತ್ ಖಲು ಪಂಚದಶೋ ಮಂತ್ರ ತತ್ಕಿಂಚಿದಿವ ದೀರ್ಘಂ ವರ್ತತೆ ಉಭಯ ವ್ಯಾಖ್ಯಾನಂ ಪೂರ್ಣಂ ನ ಭವತಿ ವ್ಯಾಖ್ಯಾನದ್ವಯಮಪಿ ಅತಃ ಶ್ವಃ ಅಥವಾ ರಾತ್ರೌ ನವವಾದನೆ ಅನುವರ್ತಯಾಮ